हर्षावहै। ओम शांति शांति शांति। पठामि संस्कृतं प्रथम अत्र आगच्छतु अत्र आगच्छतु। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैकं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणं कुर्याम विश्वं शान्तिसमन्वितम्। महोदयस्य परिचयं करणीयं अस्माकं परिचयः भवन्तः कृते भवतु अनन्तरं भवान् महोदयस्य महोदय पुनः मम नाम पवनकुमारः पञ्चवर्षात् संस्कृतार्थी कक्षा संस्कृतमाध्यमध्ये फैनान्स् विषये किञ्चित् कोशाधिकारः। पद्मनाभ महोदय। मम नाम पद्मनाभः। अहं छात्रः। तत्र बालक कूपणिन बालकस्य कार्यकर्ता वदतु। मम नाम अहं छात्रः। कार्यकर्ता भवान् वदतु तथा। नीपे जपमा मम नाम मम नाम श्रीविद्या। फुल सन्डे श्रीविद्या। मम नाम श्रीविद्या। मम नाम मरुत् वरुण मरुत् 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 गोविंद महोदयस्य पुत्रः। मम नाम मनीषः फ्रीमौण्ट् केन्द्रस्य कार्यकर्ता। मम नाम तनुजा, अहं फ्रीमौण्ट् बालकेन्द्रे बालान् पाठयामि। मम नाम हेमा, फ्रीमौण्ट् मध्ये कार्यकर्ता। फ्रीमौण्ट् नगरे कार्यकर्ता। मम नाम विजयकुमारी। अतिथिरूपेण आगतवती। मम नाम शरभेन्द्र। मम नाम विश्वासः। मम नाम विश्वासः। वाट्सप् मध्ये। ओ आं वाट्सप् मध्ये। कथं भवान् जानाति? भवता कदाचित् भाषितवान् वा? तत्र विश्वासो वासुकी। एषः आक्टिव् आन्लैन् आक्टिव् अस्ति। अहं भगवान् शास्त्रचर्चायां सर्वत्रापि भवान् अस्ति। मम नाम गोविन्दः। 97 आरभ्य संस्कृतभारतीपरिचयः पूर्णकालिकः राष्ट्रीयसञ्चालकः इति मम दायित्वः। मम नाम प्रभाकर शर्मा। आन्ध्रप्रदेशस्य भारते अध्यक्षः सामान्यसंस्कृतभारती कार्यकर्ता। संस्कृतविद्यालयस्य अहं तत्र पूर्वप्राध्यापकः। अनन्तरं तस्य पालनकार्ये रतः अस्मि। इतोपि सन्ति अहं वदामि भवतः विषये। अध्यापकः आसीत् प्राध्यापकः अपि आसीत् कोबूर् संस्कृत कालेज् मध्ये आन्ध्रप्रदेशे।
आचार्य न्यायविषये व्याकरणविषये न्यायशास्त्रे व्याकरणशास्त्रे वेदान्तशास्त्रे एक्स्पर्ट्। अनन्तरं महामहोपाध्याय इति राष्ट्रीयसंस्कृतविद्यापीठतः तिरुपतितः रिकग्नैस् अस्ति। संस्कृते शतावधानी अस्ति। महोदय तेलुगुभाषायां शतावधानं कृतवान्, संस्कृते बहवः पुस्तकानि लिखितवान् महोदय, बहूनि पुस्तकानि लिखितवान्। प्रोलिफिक् पोएट्, कवि अस्ति, रैट्स् आन् हिन्दू धर्म, गानं लेखनमपि भवति, गीतमपि गायति। अद्य प्रातः चित्रं समन्वयम्। अनन्तरं AP तेलंगाना हेड ऑफ संस्कृताति अध्यक्षः अस्ति। Lives a simple life in Kovuru and supports several out-of-town Sanskrit students in providing room, board facility. शिवल् भगिनी प्रेषितवती। किञ्चित् सान्नस्य विषये कार्यं किं प्रवर्तते भवान् किञ्चित् फ्रीमाण्ट् प्रातः वयम् अटनार्थं गतवन्तः उक्तवान्, परन्तु पुनः वदामि। अत्र तु बे एरिया इति उक्तवान् खलु महोदय, तत्र केन्द्रद्वयम् अस्ति। सैन् होसे केन्द्रम् इति वदामः, कूपर्टिनो नगरमस्ति, अनन्तरं सैन् होसे सन्निवेल् सैन् केन्द्रम् इति वदामः, अत्रत्य सञ्चालकः। अनन्तरं फ्रीमौण्ट् इति अस्ति, दक्षिणपार्श्वे अस्ति, तत्र मनीष् महोदयः चालकः। अनन्तरं सौत् सैन् होसे मध्ये एवर्ग्रीन् इति एकमस्ति, तत्र द्वितीय लघुकेन्द्रमस्ति। अनन्तरम् अत्र किं वदामः, सञ्चालकमण्डले उक्तम् आदर्शकेन्द्रमिव इत्युक्ते बृहत् केन्द्रम् इति वदामः। तत्र बालकेन्द्रमपि अस्ति, प्रौढकेन्द्रमपि अस्ति, तत्र दूरस्थशिक्षणस्य कृते केन्द्रमपि अस्ति, परीक्षा लिखन्ति जनाः। अनन्तरं साकूल् अपि अत्र कार्यं प्रचलति। प्रौढगणे L1 L2 L3 4 इति। अनन्तरं बालकेन्द्रे अपि पञ्चगणाः सन्ति। पञ्चगणाः 60 बालकाः पठितवन्तः गतवर्षे। अस्मिन् वर्षे इदानीं रिजिस्ट्रेशन् प्रचलति, पञ्जीकरणम्। अग्रिमे सप्ताहे ओरियेण्टेशन् भवति। पञ्चस्तराः किल बालकेन्द्रे पञ्चस्तराः भिन्नप्रकारेण भवति। कति कार्यकर्तारः कार्यकर्तारः सन्ति इति वक्तुं शक्नोमि। सर्वे निश्चयरूपेण कार्यमस्ति चेत् 5 वा 10 कार्यकर्तारः सन्ति। इतोपि अधिकाः एक्स्टेण्डेड् कार्यकर्तारः पाठयन्ति इति विलम्बेन यथा अत्र दक्षिणभागे तु बहूनि लघु तत्र नगराणि सन्ति, तत्र मिलित्वा एकं बृहत् केन्द्रं सैन् होसे केन्द्रमस्ति। तथैव किञ्चित् पूर्व उत्तरदिशि फ्रीमाण्ट्, प्लेसेण्टन् एवं फ्री यथा स्वतन्त्र स्वातन्त्र्यं प्राप्य एवं चिन्तयन्ति। फ्रीमाण्ट् इति भवति तत्। अपि च तत्र अन्यानि तत्र नगराणि सन्ति, मिलित्वा तत्र एकं केन्द्रं प्रवर्तते। उपविंशति प्रायः निमित्तकार्यकर्तारः सन्ति। नियतकार्यकर्तारः तु तत्र 12 ये प्रतिसप्ताहं पाठयन्ति। अस्माकं तत्र भाषावर्गेषु इत्यादिषु भागं वहन्ति। बालकेन्द्रमपि तत्र प्रचलति। 50 बालाः पञ्जीकृतवन्तः। सप्ताहद्वयानन्तरम् आरप्स्यते। तत्र 5 बालानां स्तराः, 4 प्रौढानां तत्र स्तराः, तर्हि आहत्य 10 कक्षाः अत्र प्रचलन्ति। प्रतिसप्ताहं शनिवासरे सार्धैकघण्टां यावत् भवति। ग्रीष्मकाले इत्यादिषु मासिकमेलनं सर्वं न जातं, किन्तु प्रतिमासं मिलामः। अस्माकं कार्यकर्ता
कार्यकर्तृमेलनं भवति। अन्याः अपि तत्र कार्यक्रमाः अन्यकार्यक्रमाः अपि आयोजिताः भवन्ति मध्ये मध्ये। भवतां कार्यम् अत्र अमेरिकायां सर्वत्र किमस्ति एकः सो तत्र यथा भवन्तः जानन्ति 95 मध्ये अत्र आरम्भः कार्यस्य। सो तदर्थमेव गतवर्षे 1995 तः 2015 इति कृत्वा 20 अब्ज आचरणमपि जातम्। अधुना प्रायः 30 केन्द्रेषु अस्माकं कार्यं प्रवर्तते। सो तत्र स्याण्डियागोतः आरभ्य सियाटल् पर्यन्तं इत्युक्ते मध्ये अन्यकेन्द्राणि भवन्ति। तथैव न्यू हेम्प्शैर्तः नार्त् कैरोलिना पर्यन्तम् ईस्ट् कोस्ट् मध्ये अपि डेन्वर्, टेक्सस् प्रदेशः, फीनिक्स् इत्यादि स्थानेषु, शिकागो, डेट्रायिट्, पिट्स्बर्ग् एवं प्रायः 30 स्थानेषु अस्माकं कार्यं प्रवर्तते। प्रतिकेन्द्रं यथा अत्र एतौ सूचितवन्तः तत्र कश्चित् कार्यगणः वर्तते। कुत्रचित् सानुस्य सदृशकेन्द्रे प्रायः 20 अधिककार्यकर्तारः भवेयुः। कुत्रचित् लघुकेन्द्रं तत्र जनत्रयं जनचतुष्टयं भवेत्, परन्तु एवं 30 अधिककेन्द्रेषु प्रवर्तते। सो तत्र यथा भारते अपि तत्र भिन्नवयस्कानां कृते अस्माकं पाठनशिक्षणव्यवस्था वर्तते। अत्रापि बालानां कृते एतावत्पर्यन्तं बालवर्गः इति अनेकेषु केन्द्रेषु प्रवर्तते स्म। इतः परं बालकेन्द्रमिति करणीयमिति। बालकेन्द्रं नाम बालाः अपि आगच्छन्ति, बालानां मातापितरः अपि आगच्छन्ति, प्रायः अन्ये अपि आगच्छेयुः प्रौढाः। एकस्मिन् काले एव एकस्मिन् स्थाने एव तेषां कृते शिक्षणव्यवस्था अस्ति। बालानां कृते बालवर्गाः तत्र भवन्ति। यथा एषः उक्तवान् भिन्नस्तराः भवन्ति, लघुबालाः एवम् अथवा एते भिन्नेषु वयसि सन्ति तेषां कृते तद् बालकेन्द्रमिति वदामः। अनन्तरं बालकेन्द्रं नाम प्रायः 7th स्टाण्डर्ड् पर्यन्तं तत्र आगच्छन्ति। अनन्तरं तत्र विदेशभाषारूपेण संस्कृतमिति संस्कृतम् इस् अ फारेन् लाङ्ग्वेज् फार् हैस्कूल् स्टूडेण्ट्स् इति प्रौढशालायां ये पठन्ति बालाः तेषां कृते काचित् योजना वर्तते। इदानीं 2009 तः आरभ्य सः कार्यक्रमः अधुना अस्मिन् शैक्षणिकवर्षे 2016-17 मध्ये प्रायः 200 यावन्तः बालाः तत्र पठन्ति तत् समग्रविषये। तन्निमित्तं संस्कृतभारत्या एतदपि मान्यतापि प्राप्ता अस्ति। तेन ये बालाः स्वशालासु क्रेडिट् अपि प्राप्तुं शक्नुवन्ति। तथा बालानां कृते किशोरबालानां कृते गतवर्षद्वयात् क्याम्पस् संस्कृत नेट्वर्क् इति कालेज् मध्ये अपि ये उदाहरणं बालाः प्रवृद्धाः भवन्ति, कालेज् गच्छन्ति, तत्रापि तेषां कृते किञ्चित् करणीयमिति वर्तते। अधुना तु केवलं योजनारूपेण एव कश्चित् गणः वर्तते, परन्तु कार्यक्रमः न योजितः। भवतां तत्र भाषणकार्यक्रमः आसीत् किल, तदेव तेन गणेन एव तद् आयोजितमासीत्। क्याम्पस् संस्कृत नेट्वर्क् इति कश्चित् कुत्र अस्ति तत्? इदानीं तु केन्द्रं नाम यत्र यत्र विश्वविद्यालयाः सन्ति, यत्र अस्माकं बालाः संस्कृत आसक्ताः अथवा साफल् इत्यादिकं पठित्वा गतवन्तः सन्ति, ते तत्र गत्वा चाप्टर् कुर्वन्तु इति भवति। अधुना तु तत्र यूनिवर्सिटी आफ् टेक्सस् आस्टिन् स्थानं तत्र कश्चित् तादृश चाप्टर् वर्तते। MIT मध्ये वर्तते। अनन्तरं कार्नेगी मेलन् यूनिवर्सिटी पिट्स्बर्ग् इति अस्ति, तत्र वर्तते। एवं कुत्रचित् वर्तते, परन्तु गच्छतकालेन किञ्चित् व्यवस्थितरूपेण एवं प्रति विश्वविद्यालयम् एवं CSU क्याम्पस् संस्कृत नेट्वर्क् चाप्टर् भवति इति विचारः। अनन्तरं प्रौढानां कृते अपि
तथैव एते उक्तवन्तः वर्गः प्रवर्तते तत्र यथा भारते 10 दिनात्मक सम्भाषणशिबिरं भवति अत्र तु प्रायः सानोसे मध्ये भवेत् कदाचित् अत्र तु अत्र 10 दिनात्मकं भवति अत्र सानोसे मध्ये अन्यत्र प्रायः वीकेण्ड् वर्क्शाप् भवेत् 2 वीकेण्ड्स् भवेत् कदाचित् सो भिन्न फ्लेवर्स् अत्र भवति कदाचित् कार्यालयेषु अपि जनाः तेषां समयः न भवति इति कृत्वा विरामः तत्र लञ्च् समयः भवति किल 12 to 1 तदा एव 5 दिनानि तत्र भवति एकः प्रायः तत्र संस्कृतभारती भारतं संस्कृते अमेरिका तत्र अत्र किञ्चित् वैशिष्ट्यं नाम अनुवर्तिशिक्षणे वयं किञ्चित् तत्र अवधानं दद्मः न केवलं प्राथमिकसम्भाषणशिबिरं तत्परं भारते अपि भवति बहुधा क्रियते एव अत्र तु किञ्चित् वयं किञ्चित् भिन्नप्रकारेण ये छात्राः आगच्छन्ति तेषां कृते उदाहरणं वीकेण्ड् वर्क्शाप् अनन्तरं मासत्रयं मासचतुष्टयम् अथवा कदाचित् षण्मासः ते आगच्छन्ति अभ्यासपुस्तकम् आधार्य तत्र अनुवर्तनशिक्षणं भवति अनन्तरं ते एव पुनः L2 वर्क्शाप् आगच्छन्ति अनन्तरं पुनः तेषां कृते अनुवर्तिशिक्षणम् एवं कदाचित् कश्चित् जनः अस्मासु एव अनेके संस्कृतं पूर्वं न पठितवान् परन्तु एवं वर्षत्रयम् आगत्य एवं सम्भाषणं लेखनं पठनं इत्यादिकं ज्ञातुं शक्नोति इति अस्माकं तादृश एतद् व्यवस्थां कल्पितवन्तः प्रायः समग्रदेशे अहं चिन्तयामि 200 अधिककार्यकर्ताः सन्ति ये प्रतिदिनं प्रतिसप्ताहं प्रायः घण्टाद्वयं वा कार्यं निमित्तं संविधानं दद्युः तथा अन्यत् किमपि एषा महोदय परिचयः नमस्कारः मम नाम सन्ध्या वाशिस्वती कुप्पिलिनगरे वसामि बेङ्गळूरु हुब्ळि ओ अत्र कुप्पटिनो नगरम् इति नगरस्य नाम अस्ति तत्र वसामि 2003 आरभ्य संस्कृतभारत्याः परिचयः अस्ति किञ्चित् पठनमपि कृतवती पाठनमपि प्रचलति प्रशिक्षणवर्गस्य दायित्वम् अस्ति मम प्रतिवर्षं प्रशिक्षणवर्गं चलति अत्र इत्युक्ते अहम् एकाकिनी एव न दायित्वमस्ति परन्तु सर्वे अपि मिलित्वा कार्यं कुर्मः तत्र अस्मिन् वर्षे अग्रिममासे प्रायः प्रशिक्षणवर्गं कुर्मः इति विचारः अस्ति तत्र नूतन शिक्षकाः अपि तत्र आगत्य प्रशिक्षणं प्राप्नुवन्ति यतः ये जनाः पूर्वं न पाठितवन्तः परन्तु पाठयितुम् इच्छुकाः इति अपि च ये जनाः पूर्वमपि प्रशिक्षणवर्गं गतवन्तः पठितवन्तः तत्र पूर्वं शिबिराणि चालितवन्तः शिबिराणि इति सर्वं ते अपि येषाम् अनुभवः किञ्चित् वर्तते ते अपि तत्र आगत्य प्रशिक्षणं पुनः प्राप्नुवन्ति अत्रत्य प्रशिक्षणवर्गः किञ्चित् भिन्नः तत्र तु आवासीयप्रशिक्षणवर्गः 10 दिनात्मकं भवति क्याम्प् इव भवति अत्र तु वीकेण्ड् मध्ये शनिवासरे 9 to 5 भवति भानुवासरे 9 to 2 भवति तथा सार्धैकदिनस्य प्रायः 12 घण्टा यावत् तावदेव अत्र किञ्चित् संस्कृतभारतविषये परिचयः तेषां कृते किं कुर्मः कथम् अस्माकं धारणा अहं किञ्चित् तत्र पाठनं कथं पाठनीयम् इति उपस्थापनम् इत्यादिकं तद् पाठयामः अनन्तरं व्यवस्थारूपेण किं किं करणीयमस्ति तादृशं लघुरूपेण भवति अत्र यथा भारते भवति तथा न भवति दूरं सर्वेषामपि एकस्य स्थानस्य अन्यस्य स्थानमपि बहु दूरं भवति कार्याणि त्यक्त्वा एव आगच्छेयुः Now Sanskrit people know Telugu or we can speak Telugu. अभिमानी पूर्णाभिमानी पूर्वदिने न्यायशास्त्रविषये पृष्टवान्
न्यायशास्त्रग्रन्थस्य अनुवादाः किमर्थं न क्रियन्ते इति समाधानं उक्तवान्। महोदय भवतः कार्यविषये किञ्चित्। मम अहं तु प्रत्याभियान्त्रिकोऽस्मि, तथैव अभियान्त्रिककलायाः संस्कृतप्रसारे कथं प्रयोगः शक्यः इति मम किञ्चित् स्वतन्त्रं कार्यं वर्तते। यथा कोशानां प्रकाशनं, कोशाः पुस्तकेषु सन्ति, यथा जङ्गमदूरवाणीषु आगच्छेयुः, सरलतया शब्दानाम् अर्थान् वयम् अवगन्तुं शक्नुमः, अथवा कस्यचित् धातोः सर्वेषु अपि लकारेषु रूपाणि कथं भवन्ति इति झटिति द्रष्टुं शक्नुमः। तादृशी व्यवस्था कथं कल्पनीया, अपि च OCR कैरेक्टर् रिकग्निशन् इत्यादिकं कथं करणीयम् इत्यादिषु विषयेषु मम रुचिः वर्तते। किञ्चित् कार्यं करोमि। तदनन्तर मम अन्यत्र प्रकल्पः वर्तते, यत्र वेदानां ऋग्वेदस्य चित्रीकरणम् इति, तत्र बहु मन्दगत्या प्रगतिः चलति। तदनन्तरम् एवमेव मुद्रणानां सङ्ग्रहणं, पुस्तकानां सङ्ग्रहणं, चित्रीकरणम् इति मम कार्यं। मम वाट्सप् मध्ये वा कुत्रचित् भवान् बहु सन्निहितः अस्ति। ओ एवम्, एतेषु दिनेषु वाट्साप् एकवारमत्र वाट्साप् नष्टः अभवत्। तदनन्तरम् अहं किमपि तस्य वदन्ति हेङ्ग् औट् तद्वारा कृतं, भवान् समाधानं दत्तवान् कृते। भवते जनद्वयं प्रतीक्षां कृतवन्तः इति। आं, कथमिव भवान् अत्र आगतः इति न कश्चित् जानाति स्म अस्मिन् देशे। नरेन्द्रार्यः पश्चात् सूचितवान्। पश्चात् भवतः सम्पर्कम् अहं सङ्गृह्य रक्षितुमिच्छामि। किन्तु अहम् अत्र पाठनार्थमिव आगतवान्, अतः कृष्णमहोदयः इति। अतः तेषां व्यवस्था तैरेव क्रियते इति मत्वा अहं विशेषतः किमपि न सूचितवान्। परिचयः। मम नाम सुमलता। अहं वर्षद्वयात् पूर्वमेव भारतदेशः परिचयम् अभवत्। इदानीं L4 मध्ये पठन्ती अस्ति। L1 मध्ये पाठयति। उत्साह भवतः कथं प्रयत्नः चलति? जानाति वा? अहं नवमवर्गे पठामि। अहम् उत्साही अस्ति वा अनुत्साही अस्ति वा? प्रथमम् उत्साहः वर्तते वा पठितं पठनं वा? बहु उत्साही किञ्चित् उत्साही अस्मिन् वयसि भवत्याः कार्यं केन्द्रे बालान् करोति भवती भवत्याः तत्र फ्रीमाण्ट् मध्ये कार्यकर्तृरूपेण किञ्चित् कार्ये साहाय्यं करोति बालकेन्द्रेषु अन्यकार्ये। भवताम् अतिथिरूपेण कथमस्ति अत्र जीवनं? संस्कृतं न जानाति। भवती जानाति खलु? अपि च अनन्तरं कार्यक्रमः भवान् वदतु, वयं शृण्मः। प्रथमम् एकं गीतं गायतु इति प्रार्थये, यत् भवान् मार्गे उक्तवान् प्रथमगीतम् उपरि स्थापयतु। उपरि ते विषयः नास्ति, जनाः इतोपि सन्ति तर्हि तदा उपरि उपविशामि। इदानीं पर्याप्तम्। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयति अखिलशक्तिधरस्वधाम्ना
अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं। या सत्संस्कृति संप्रदाय जननी या सर्वविद्या प्रसूः या देशस्य जनस्य सर्ववचसाञ्च ऐक्यप्रदानोद्यता या वेदोपनिषत् पुराणचय सत्काव्यश्रिया राजते सा भाषाद्युसदां सदा विजयताम् आचन्द्रतारारुणम्। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरं वन्दे भारतमातरम्। स्वधाम्ना काण्डेन प्रतिहततमस्काण्डमनिशं सुधासध्र्यक्दृभ्याम् अनितविनयिच्छात्रनिकरं मुधा कुर्वत् श्रेष्ठप्रतिभटवचो हेतुरहितं निधायान्तर्वन्दे हयवदनरूपं हृदि गुरोः। तथाय नमः। प्रथमं भवतां कार्यं दृष्ट्वा भवतां भाषामपि श्रुत्वा तत्र रुक्मिणी वदति कृष्णं प्रति श्रुत्वा गुणान् भुवनसुन्दर शृण्वतां ते निर्विश्य कर्णविवरं हरतोऽङ्गतापं रूपं दृशां दृशिमताम् अखिलार्थलाभं त्वय्यच्युत आविशति चित्तम् अपत्रपं मे इति रुक्मिणी कृष्णं प्रार्थयति। कृष्णस्य कृते सन्देशं ददाति। श्रुत्वा गुणान् भुवनसुन्दर, हे भुवनसुन्दर कृष्ण, भुवनसुन्दर एव न वनसुन्दरः न सुन्दरः, नृसिंहस्वामिरूपेण न सुन्दरः, एवं सुन्दरस्य सामान्यतः अपि सुन्दरः। भुवनसुन्दरः वनसुन्दरः रामः, न सुन्दरः नरसिंहः, एवं सुन्दरः सामान्यजनः इव गोपबालकवदपि तिष्ठति। अतः हे भुवनसुन्दर शृण्वताम् अङ्गतापं हरतः तव गुणान् अहं श्रुत्वा अहं मम चित्तम् अहं किमपि नास्ति, मम चित्तम् अपत्रपं त्रपां त्यक्त्वा लज्जां त्यक्त्वा भवति अनुरक्ता अभवत् इति वदति। एवमेव रूपं दृशां दृशिमताम् अखिलार्थलाभं, दृशां दृशिमतां दृशाम् अखिलार्थलाभं भवतः रूपम् इति तस्य भगवतः रूपं दृष्ट्वा एवं तस्य गुणान् श्रुत्वा यथा श्रीकृष्णस्य रुक्मिण्याः चित्तं लज्जां त्यक्त्वा यथा कृष्णमेव आश्रितम् अभवत् तद्वत् ममापि प्रथमपर्याये अमेरिका आगमनं, तत्रापि सर्वत्रापि शुद्धसंस्कृतश्रवणं। यद्यपि भारतदेशेपि कार्यकर्तॄणां मेलनं भवति, तत्रापि अहं शृणोमि, किन्तु किञ्चित् व्यत्यासेन। केचन तत्रापि सम्यक् भाषया व्यवहरन्ति, किन्तु बहवः अपशब्दानपि वदन्ति, किन्तु अत्र तु अहं सुशब्दान् श्रुत्वा, नाम अधिकप्रतिशतं सुशब्दाः अत्र सन्ति, तत्र मध्यप्रतिशतं संस्कृतशब्दाः सुसंस्कृताः सन्ति। अतः एतत् श्रुत्वा अहम् अतीव आनन्दं प्राप्नोमि। यतः अत्र वातावरणमपि बहु कष्टसाध्यं, तथापि कष्टसाध्यं वातावरणं साधयित्वा एव खलु भाषणं, प्रतिदिनमपि भाषणं कर्तुम् अवकाशोऽपि न भवति। जनानाम् अत्र मौनं साधनं भवति। सर्वेषामपि पार्श्वजनः अस्ति चेदपि नेत्रनिमीलनं कृत्वा तदेव भाषणं।
तदेव तालु किञ्चित् विशालीकृत्य एवं कृत्वा नेत्र एतदेव भाषणम् एवं कृत्वा तदेव भाषणं भवति। तथा न कृत्वा अत्र संस्कृतेन भाषणं कुर्वन्ति इत्युक्ते मम अतीव आनन्दः भवति। ममापि लज्जा भवति। लज्जां त्यक्तवान् अत्र भवतां सन्निधौ। एवम् अन्यत्रापि रूपं दृशां नाम कार्यमपि दृष्ट्वा इत्युक्ते यत्र यत्र गच्छामि तत्र तत्र भारतीयसंस्कृतिजीवनं पश्यामि। गृहे मातापित्रोः प्रयत्नः महान् चलति। मातापितरः सर्वेपि चिन्तयन्तः सन्ति अत्र वयं तु भारतीयपरिवारेण वृद्धिं प्राप्य बहु कथमपि धनार्थं वा इतरकार्यार्थं वा उद्योगार्थं वा अत्र आगताः। अस्माकं संस्कृतिः अस्ति, किन्तु अनन्तरं जनानां कथम् अस्माकं पुत्राणां पौत्राणाम् अमेरिकायाम् उत्पन्नानां मोहेन अमेरिकायां जन्म दत्तवन्तः वयं, किन्तु तथा जन्मदानानन्तरं तेषां स्वभावोऽपि एतद्देशीय स्वभावः न भवतु इति चिन्तयन्तः सन्ति अत्र मातापितरः। बहूनां मातापितॄणां मेलनम् अभवत्, पुत्राणां पुत्रीणामपि मेलनम्। अहं वृद्धः खलु, यतः बालकैः सह क्रीडति वा न वा इति सन्देहेन बालकानां समावेशं न कल्पितवन्तः केऽपि, किन्तु वृद्धानां शुद्धानां युवकानां मध्यवयस्कानां कश्चन समावेशः भवति। ये परितापं प्राप्नुवन्ति तेषां समावेशम् अहम् अधिकं पश्यन् अस्मि। अतः दृष्ट्वापि एतादृशकार्यं भारतीयसंस्कृत्यर्थं सुदूरम् आगमनं 20-30 मात्रा परिमितं दूरम् आगत्य एवं 30-40 कदाचित् इतोपि अधिकदूरमपि आगत्य भाषणं कर्तुं वा समावेशार्थं वा भारतीयसंस्कृतिवर्धनार्थमपि प्रयत्नं कुर्वन्ति। विशेषेण भवन्तः सर्वेपि संस्कृतभाषां एकं साधनं स्वीकृत्य संस्कृति संरक्षणार्थं संघटनार्थं प्रयत्नं कुर्वन्ति इति अहम् अतीव एतादृशकार्यं दृष्ट्वा आनन्दं प्राप्नोमि। भारतदेशेपि समावेशाः भवन्ति, किन्तु 10 किलोमीटर् दूरतः अपि ते आगन्तुं कष्टम् अनुभवन्ति, किन्तु तदपि मासस्य एकवारं, मासस्य 6 मासानाम् एकवारं वा मासद्वयस्य एकवारं वा इति कल्पयामश्चेदपि प्रथममासे यथा भवति तथा पुनः द्वितीयमासे तथा संख्या जनानां न भवति। एवं विविधकार्यं भवति। भवतां शनिवासरे रविवासरे एव विरामः, तथापि शनिवासरमपि रविवासरमपि एतत् कार्यार्थं युञ्जते भवन्तः इति कृत्वा अतीव आनन्दम् अनुभवामि। अतः अहं किं वदामि इति ममैव सन्देहः अस्ति। अतः किं वदामि, प्राग्गीतं गायामि वा अन्यगीतं गायामि? साधकस्य एष समयः पूर्णं गीतवान् वा अहं न गीतवान् वा? तत्र एष समयः साधनार्थः तत् पूर्णं गीतवान् इति मन्ये। न गीतम्। एष समयः साधनार्थः सार्थकः क्रियतां पुनरलभ्य सदवकाशो वृथा न क्रियताम् इति न श्रुतमिव भाति। अतः तद् गीतं गापयामि, तदनन्तरमपि भवान् श्रावयितुं शक्नोति। अतः एष समयः साधनार्थः सार्थकः क्रियतां पुनरलभ्य सदवकाशो वृथा न क्रियतां, वृथा न क्रियतां, वृथा न क्रियतां। ब्राह्मसुमुहूर्तोऽयमधुना, ब्राह्मसुमुहूर्तोऽयमधुना चिन्तनं कार्यं संस्कृतेरभिवर्धनार्थं समयी श्रद्धेयं, संस्कृतेरभिवर्धनार्थं समयी श्रद्धेयं। मित्रमणयः समुत्तिष्ठत मास्तु वशयनं। भारतदेशे उक्तवान्
अत्र शयनं न कुर्वन्त्येव तथापि गीते अस्ति इति कृत्वा वदामि मित्रमणयः समुत्तिष्ठत मास्तु शयनं सुप्रभातं संस्कृतारुणपूर्वसन्ध्येयं सुप्रभातं संस्कृतारुणपूर्वसन्ध्येयम् एष समयः साधनार्थः सार्थकः क्रियतां पुनरेकवारम् एष समयः साधनार्थः सार्थकः क्रियतां पुनरलभ्य सदवकाशो वृथा न क्रियतां वृथा न क्रियतां वृथा न क्रियताम् गता रात्रिः गताः क्लेशाः गतं संभ्रमणं गता रात्रिः गताः क्लेशाः गतं संभ्रमणम् आत्मविस्मृतिरतिक्रान्ता स्मरत विक्रमणम् युवकिशोराः स्वयं कार्यं कण्टकोद्धरणम् युवकिशोराः स्वयं कार्यं कण्टकोद्धरणं नवं संक्रमणं चिरसुषुप्तिः पुनर्माभूत् चिरसुषुप्तिः पुनर्माभूत् भजत जागरणं भजत जागरणम् एष समयः साधनार्थः सार्थकः क्रियताम् एष समयः साधनार्थः सार्थकः क्रियताम् पुनरलभ्यः सदवकाशो पुनरलभ्यः सदवकाशो वृथा न क्रियताम् वृथा न क्रियताम् वृथा न क्रियताम् धर्मनिधये बुधार्काय विधेयमेवार्घ्यम् धर्मनिधये बुधार्काय विधेयमेवार्घ्यम् पदं कर्तुः पामरशिशोः प्रथमसत्करणम् पदं कर्तुः पामरशिशोः प्रथमसत्करणम् साधनपराः मातृचरणे जीवनं देयम् साधनपराः मातृचरणे जीवनं देयम् संघटनया धैर्यधनिभिः पुरस्सरणीयम् संघटनया धैर्यधनिभिः पुरस्सरणीयम् संघटनया धैर्यधनिभिः पुरस्सरणीयम् पुरस्सरणीयम् एष समयः साधनार्थः सार्थकः क्रियताम् एष समयः साधनार्थः सार्थकः क्रियताम् पुनरलभ्य सदवकाशो पुनरलभ्य सदवकाशो वृथा न क्रियताम् वृथा न क्रियताम् वृथा न क्रियताम् वृथा न क्रियताम् प्रतिक्षणमपि संस्कृतार्थं किमपि सञ्चिन्त्यम् प्रतिक्षणमपि संस्कृतार्थं किमपि सञ्चिन्त्यम् प्रतिरसनमपि अमृतवाण्याः भवतु लघुनृत्यम् प्रतिरसनमपि अमृतवाण्याः भवतु लघुनृत्यम् साधनपरा प्रतिक्षणमपि संस्कृतार्थं किमपि सञ्चिन्त्यम् प्रतिरसनमपि अमृतवाण्याः भवतु लघुनृत्यम् प्रतिपदमपि प्रियं भूयात् संगतार्थानां प्रतिपदमपि प्रियं भूयात् संगतार्थानां प्रतिसदनमपि सुवृष्टि स्यात्
प्रतिसदनमपि सुवृष्टिः स्यात् संस्कृतश्रीणां संस्कृतिश्रीणां प्रतिसदनमपि सुवृष्टिः स्यात् संस्कृतश्रीणां संस्कृतिश्रीणां प्रतिसदनमपि सुवृष्टिः स्यात् संस्कृतश्रीणां संस्कृतिश्रीणाम् एष समयः साधनार्थः सार्थकः क्रियताम् पुनरलभ्य सदवकाशो वृथा न क्रियताम् वृथा न क्रियताम् वृथा न क्रियताम् वृथा न क्रियताम् शृणुत वदत च पठत लिखत च चिन्तनं कुरुत शृणुत वदत च पठत लिखत च चिन्तनं कुरुत प्रणति सेवा प्रश्नकरणैः प्रणति सेवा प्रश्नकरणैः अर्थमनुवृणुत इह सुतपसः तमसि सूर्यात् इह सुतपसः तमसि सूर्यात् धियः प्राप्स्यामः प्रयत प्रशमहृदयाः प्रयत विषयाः साधनं कुर्मः प्रशमहृदयाः प्रयत विषयाः साधनं कुर्मः साधनं कुर्मः एष समयः साधनार्थः सार्थकः क्रियताम् पुनरलभ्य सदवकाशो वृथा न क्रियताम् वृथा न क्रियताम् वृथा न क्रियताम् एवं वृथा न क्रियताम् इति उपदेशमिव गीतं गापयामि अहमधिकं गानेनैव अहम् एवं कालं यापयामि किन्तु तथापि तत्र विषयः भवद्भिः सर्वैरपि ज्ञात एव अतः कार्यकर्तृलक्षणम् एवमेव भवति अतः वयं सर्वेपि संस्कृतभारती कार्यकर्तारः एवं कार्यं कुर्वन्तः एव स्मः महोदयः आगमनसमये एकं प्रश्नं कृतवान् किमर्थं संस्कृतम् इति एकं तु गीतं पूर्वैः अन्यैः कृतं गीतमस्ति किन्तु मयापि एकं गीतं चिन्तितं तत्पूर्वं मातृभाषायाः आवश्यकताविषये किञ्चित् वक्तव्यमिति अहं चिन्तितवान् तत् किञ्चित् वदामि स्वेच्छाभावसमादराय स्वेच्छाभावसमादरा सुहृदयाविष्कारसम्भूतिकृत् स्वेच्छाभावसमादरा सुहृदयाविष्कारसम्भूतिकृत् पारम्पर्यवसुन्धरा सुममता सन्धारणायाश्रया प्राचां शीलनिधिः सुसंस्कृति धरा विज्ञानमूलालपा स्पष्टज्ञान विधिर्मुदां प्रतिकृतिर्मन्मातृभाषा हिता मातृभाषा विषये किञ्चित् वक्तव्यमिति महोदयः सूचितवान् मातृभाषा नाम अत्रत्यानां मातृभाषा द्वयं भवति अथवा त्रयं भवति चतुष्टयं भवति यतः सर्वेपि मातृभाषा इत्युक्ते संस्कृतमेव वयं सर्वेपि संस्कृतभारत्यां मातृभाषां चिन्तयामः अतः मातृभाषा प्रीतिरावश्यकी स्वस्वप्रान्तभाषा अपि भारतदेशतः आगतानां सर्वेषामपि स्वस्वप्रान्तभाषा भवति अतः पंजाब सिंधु गुजरात मराठा इत्यादि भाषाः सन्ति देशाः यथा तथा
भाषाः अपि सन्ति। 56 देशाः, 56 भाषाः, 56 संस्कृतयः अपि संस्कृतेन वशीकृताः पूर्वकाले। भाषा 56 भाषा, इदानीं 14 वा 15 वा भाषाः सन्ति भारतदेशे, अधिकभाषाः न सन्ति। केचन लेखनार्थं न सन्ति भाषाः, तादृश्यः भाषाः द्वित्राः सन्ति। किन्तु सर्वासामपि मातृभाषाणामपि मातृभाषा, मातृभाषा मातृभाषाणां भवतु भाषा राष्ट्रभाषा भारतीयानाम् इति वयं संस्कृतभारतीगीतेषु वयं शृणुमः एव। अतः मातृभाषा मातृभाषाणाम् इति कृत्वा संस्कृतभाषां जानीमः वयम्। एवं तत्तत् प्रान्तभाषामपि जानीमः। एवं परिचयवशात् हिन्दीभाषामपि प्रायशः सर्वेपि जानीमः। एवं आङ्ग्लं जीवनकरम् इति भ्रमं प्राप्य वयं जीवनभाषा आङ्ग्लभाषा इति मत्वा अपि वयं तद्विना जीवनं नास्ति, व्यवहारः नास्ति इत्यपि वयं चिन्तनं कुर्वन्तः स्मः। अतः आङ्ग्लभाषामपि सर्वेपि जानीमः। अतः साधारणतया 4 भाषाः अस्माकं सन्ति। 4 भाषाः सन्ति, 4 मातरः अपि सन्ति अस्माकम्। अहं तु चिन्तयामि भूमिरियं भारती जन्मदायिनी जननी। भूमिरियं भारती एका, जन्मदायिनी जननी। संस्कृतिरपि सापि एका माता। संस्कृतं चतस्रो हि मातरः। किन्तु भाषारूपेण चिन्तयामः तर्हि तत्र 4 भाषाः अनिवार्याः इति वयं भारतीयाः चिन्तयामः। अत्रत्याः आङ्ग्लम् अमेरिका भाषाञ्च द्वयं जानन्ति इति मन्ये। तेषां भेदः अपि अस्माभिः न ज्ञायते। का अमेरिका भाषा, का आङ्ग्लदेशीय आङ्ग्लभाषा इति वयं न जानीमः। अहं तु न जानामि। अत्र तु अन्यापि भाषा एका अस्ति, सा किन्तु लिपिः सर्वत्र समाना अस्ति, किन्तु सापि अन्या भाषा। देशः दक्षिणे देशः मेक्सिको, मक्षिका भाषा। अतः एवं रीत्या लघु विविधाः। अहमत्र पश्यामि, यत्र यत्र पश्यामि तत्र तत्र नूतनशब्दं रचयितुम् इच्छामि। अत्र फ्रान्सिस्को इत्यस्य अहं पूर्वदिने एकं प्रहेलिकारूपेण न केवलं किञ्चित् चिन्तनरूपेणैव अहं लिखितवान्। तद् वदामि। अत्र स्वर्णद्वारमिदं विभाति कपिलारण्यस्य। कपिलारण्यस्य एतत् स्वर्णद्वारं, पश्चिमद्वारं वा दक्षिणद्वारं वा भवन्तः निर्णयं कुर्वन्तु। अतः स्वर्णद्वारमिदं विभाति कपिलारण्यस्य सत् प्राणशीर्षाभिख्यम्। प्राणशीर्षा शब्दादेव फ्रान्सिस्को आगतं। नाम अत्र आगताः भारतीयाः पूर्वपदं किमिति कृपया एतदपि आलोचयन्तु इति तदर्थम् अहं वदामि। अत्र एतत् संस्कृतमूलं कर्तुं शक्यते इति एकं चिन्तनं कुर्मः तर्हि अस्माकं प्राचीनसंस्कृतेः एकं परिशोधनं कर्तुं शक्यते। तदपि अत्रैव भवति। अत्रैव भवति। किमर्थमित्युक्ते सत् प्राणशीर्षाभिख्यं फ्रान्सिस्को इत्यस्ति खलु। फ्रान्स् इत्यत्र प्राणशब्दः किञ्चित् लभ्यते। शिस् इत्युक्ते शीर्षं तत्र लभ्यते। को शीर्षक स्वार्थकप्रत्ययः। अतः सन् इति वयं सतां सर्वेषामपि सज्जनानां पूर्वपदरूपेण सन् अस्माकं भारतदेशेपि सन् विवेकानन्दः इति न वदामः, किन्तु विवेकानन्दः इत्युक्ते सन् इति अस्माकं दृष्टिर्भवति। रामकृष्णपरमहंसः एकः सन्। अतः सन्तः सत् शब्दं तथा वयम् उपयुञ्ज्महे। अत्र तु सन् इति केवलम् उपयुञ्जते।
जनाः। अतः तत् प्राणशीर्षाभिख्यम्। अत्र भवतां समीपे गूगुल् अपि अत्र सृष्टं, तदर्थमेव गूगुल् अत्र सृष्टमिति कृत्वा भाषाशास्त्रपरिशोधनमपि भवद्भिरेव कर्तुं शक्यते। एकः महान् विचारः अत्र कर्तुं शक्यते इति मया ज्ञातं। किमर्थम् इत्युक्ते गूगुल् अपि गूगुल् न, तत् खाखिलम् इति नाम कृतवान्। तमिळजनाः वा भवन्तः मूलतः? न। किन्तु तमिळजनानां पञ्च अक्षराणां मध्ये एक अक्षरद्वयमेव भवति। वर्गाक्षरेषु प्रथमाक्षरं अन्तिमाक्षरं भवति। मध्याक्षराणि सर्वाणि लुप्यन्ते किन्तु उच्चारणेन ते जानन्ति। एकवारं गा इति वदन्ति, एकवारं का इति वदन्ति, खा इति वदन्ति, एकवारं घा इति वदन्ति। किमिति स्पष्टता नास्ति। स्पष्टता नास्ति इति ते न चिन्तयन्ति, वयं चिन्तयामः। अतः एवं खा घा गा का अनयोर्भेदो नास्ति इति अहं चिन्तितवान्। अत एव गूगुल् इत्यस्य खाखिलम् इति कृतवान्। अत्र उच्चारणे ओकारः, अत्र किमपि युकारः अस्ति तर्हि उकारः वक्तव्यः, ओ अस्ति तर्हि ओ एव वक्तव्यम्, ए अस्ति तर्हि ए एव वक्तव्यम्, आ इति न वक्तव्यम् इति नियमः नास्ति। अचां नियमरहिता भाषा इति कृत्वा आ स्थाने ऊ स्थाने या इति वक्तुं वयमपि समर्थाः। अतः गूगुल् इत्यत्र खोखिल् इति किमपि कर्तव्यं, किन्तु अहं खोखिल् इति किमपि न कृत्वा खाखिलम् इति कृतवान्। खे एव अखिलम् अस्ति इति कृत्वा खे अखिलं भवति। अतः गूगुल् शब्दस्य कुत्र रक्षणं कुर्वन्ति? केवलम् अत्रैव तिष्ठति वा? विश्वजनानां सर्वेषाम् अक्षराणाम् अत्र निधिर्भवति वा? अथवा ज्ञानानां सर्वेषां रक्षणम् अत्रैव भवति वा? तथा नियमस्तु नास्ति इति मन्ये भवन्तः वैज्ञानिकाः। अतः अहं तु चिन्तितवान् आकाशे एव स्थापयन्ति। अस्मदीयाः पूर्वं शब्दं कुत्र स्थापितवन्तः? आकाशे एव स्थापितवन्तः। इदानीं वयं यद्यद् वचनं वदामः सर्वस्यापि वचनस्य रक्षणं भवति। कुत्र भवति? अखण्डे आकाशे भवति रक्षणं। वयं तत् पूर्वजनानामपि शब्दं श्रोतुम् अत्रैव एकं परिशोधनकेन्द्रमस्ति, नासा इति। चिन्तनं कुर्वन्तः सन्ति तत्र पूर्वेषां वचनं कथं श्रोतुं शक्नुमः वा, श्रोतुं शक्नुमः। इदानीम् अस्माकं तस्य केन्द्रस्य नाम किं? नासा इति अस्ति। नासा केन्द्रद्वारा सर्वमपि प्रामाणिकं भवति इति वदन्ति। अत एव द्वारकानगरम् अस्ति इति नासा जनाः वदन्ति, तर्हि अङ्गीकुर्वन्ति जनाः, इदानीं भारतीयजनाः। इदानीं कुत्र अस्ति इत्युक्ते चरित्रे नष्टमपि नगरं ते उत्थापयन्तः सन्ति, चरित्रे नष्टमपि रामसेतुं ते दर्शयन्तः सन्ति। अतः एतत् एवमेव पूर्वभाषामपि ते पुनः दर्शयितुं शक्नुवन्ति। वयं यदि एवं परिशोधनं कुर्मः तर्हि, शब्दानां परिशोधनं कुर्मः तर्हि एतदेकं महत् कार्यम् अस्माकम् अत्रत्यानां भवति इति अहं चिन्तयामि। अतः गिरिदृश्य मौण्ट् किमपि अस्ति तत्र मौण्ट् व्यू इति उक्तवन्तः। तत्र गिरिदृश्य खाखिलं, पर्वतात् वयं पश्यामः तर्हि सर्वं खम् अखिलं खे अखिलं सर्वं दृश्यते। खे अखिलं वा भवतु, खमेव अखिलं वा भवतु, खाखिलं तदेव गूगुलं भवति। अतः गिरिदृश्य खाखिल सुरक्तोद्यान विभ्राजितम्। अहं रक्तोद्यानम् अद्य प्रातरेव गत्वा दृष्ट्वा आगतवान्। रक्तोद्यानम् इत्युक्ते रक्त रक्त रड्ड रड्ड रेड् एवं तावत् परिवर्तनं भवति भाषायाम्। अतः उद्यानम् इत्युक्ते क्रमबद्धं वनमेव उद्यानं भवति, अक्रमबद्धम् अरण्यं भवति, क्रमबद्धम् उद्यानं भवति। उद्यानं उड्डयानं तदेव वुड् इति भवति। तत्र अनावश्यक अक्षराणि वकारः वा इत्यादि भवति। अतः सुरक्तोद्यान विभ्राजितं, गिरिदृश्य खाखिलेन विभ्राजितं, सुरक्त उद्यानेनापि विराजितम्। एवं श्रीलम्बोदर दुर्गमार्गमपि अहं दृष्टवान्। लम्बोदरं नाम किं? लाम्बर्ड् किमपि वदन्ति। लम्बोदर एव तत्। लम्बोदरवत् गणपतिवत् तदस्ति इति कारणतः अहं लाम्बार्ड् इति न वक्तव्यं, लम्बोदर
क्षेत्रमिति वयं वदामः, विनोदेन वा वदामः, संस्कृतशब्देन यदि वदामः तर्हि अस्माकमपि आनन्दः भवति, नूतनसृष्टिकल्पनार्थमपि अवकाशः भवति इति भवतां प्रेरणार्थं पुनः अहं किञ्चित् श्रावयितुमिच्छामि। लम्बोदरदुर्गमार्गलसितं मीलालपप्रीतिदम्, अत्र मिल्पिटस् इति एकः ग्रामः अस्ति इति, तत्र मिल्पिटस् किमिति मया न स्फुरितम्। एते सर्वेपि तेलुगुजनाः मेलुपीठम् इति स्थापितवन्तः। मेलु इत्युक्ते तेलुगुभाषायां श्रेयः, श्रेयः पीठम् इति। तत् अहं तत्र तद् न जानामि, किन्तु मिलः मिलनं निमीलनं, किन्तु मील् इति वक्तुं इकारस्य ईकारस्य भेदः नास्ति। किं कुर्मः, अतः वयं मील् पीठस् इत्यपि वक्तुं शक्नुमः। मील् पीठस्, मील् प्रीडस्, मील् प्रीतिदम् एवरीत्या बहु कल्पनं कृतवान्, अत्र कष्टं प्राप्तवान्। तथापि मीलालपप्रीतिदं, मीलम् एवं मीलनं नेत्रनिमीलनं कृत्वा आलपनं कुर्वन्ति, तदेव आलपनमिति। मील आलपनम् एतदेव प्रीतिकरं यत्र भवति तादृशम् एतत् स्थानं मीलालपप्रीतिदं। शान्ताक्रूरसती प्रदेश विलसत्, अत्र शान्ता अक्रूरसती अस्ति। अक्रूर शान्ता क्ल्यारा इति वदन्ति, क्ल्यारा किम् इति वयं न जानामि, अतः क्ल्यारा क्रारा स्यात्, अक्रूरः अस्ति, अत एव शान्ता अक्रूर इति, अक्रूरा इति वक्तुमपि शक्यते, अक्रूरः अक्रूरा इति वक्तुं शक्यते। किन्तु अक्रूरा एका अक्रूरस्य पत्नी अपि स्मर्यते चेत् सम्यक् भवति। अक्रूरः महादानपरः, अतः अक्रूरपत्नी अप्रसिद्धा दानकरी। अक्रूरः प्रसिद्धदानकर्ता, सर्वेषां यदि आवश्यकं ददाति, भागवते तस्य चरित्रमस्ति, किन्तु अक्रूरपत्न्याः चरित्रं न भवति। भारतीयसम्प्रदाये कुत्रचित् पत्नीनां चरित्रं न भवति, अतः भयं न कुर्वन्तु, तद्वारा किं पत्न्यां चरित्रमेव नास्ति इति। अतः पुरुषस्य चरित्रं पत्न्यः एव कुर्वन्ति भारतदेशे, अतः पत्नीनां चरित्रं नास्ति। अतः पुत्रः उत्पन्नः भवेत्, सः सुगुणवान् भवेत् इत्युक्ते पत्नीनां क्रिया एवं मातॄणां क्रिया एव, अन्या क्रिया कापि तत्र कार्यं न करोति। माता मूलमिति कृत्वा बहिः न ज्ञायते, वृक्षस्य मूलमेव बहिर्ज्ञायते तर्हि वृक्षः पतति। अतः मातरः सर्वापि मूले स्थित्वा वृक्षस्य रक्षणं कुर्वन्ति, पुरुषवृक्षाणां सर्वेषामपि रक्षणं कुर्वन्ति मूलरूपाः मातरः। अतः तादृश मातृ स्थानमिति कृत्वा, किन्तु अहं शान्ता क्ल्यारा मध्ये शान्ता अक्रूराम् अहं दृष्टवान्, अतः अक्रूरी भवति, रा वक्तुं न शक्यते इति कृत्वा पत्नीवाचकं चेत् पुंयोगादाख्यायाम् इति स्त्रीत्वं भवति तत्र, अतः अक्रूरी इति वक्तव्यं, किन्तु अक्रूरा इति अत्र अस्ति, अतः अक्रूरसती इति उक्तवान्। अकारस्य आकारस्य भेदो नास्ति अत्र, अतः अक्रूरसती प्रदेश विलसत्। अत्र हा हा हू हू इत्यादयः गन्धर्वाः दृष्टाः तत्र, किन्तु हा हा हू हू इत्यादयः इत्यस्ति तत्र, हा हा हू हू इत्यादयः गन्धर्वाः, तत्र याहू इति एकः गन्धर्वः, एवम् अन्यः अपि कोऽपि भवति, एवम् इत्यादयः गन्धर्वाः अपि अत्र भवन्ति इति। एतदर्थं याह्वादिगन्धर्ववत् एतत् अहं स्वर्णद्वारमिदं विभाति कपिलारण्यस्य इत्येकं श्लोकम् अहं रचितवान्। एतत् सर्वं किमर्थमहं श्रावितवान् इत्युक्ते, एवं रीत्या परिशोधनं कर्तुं संस्कृतभाषा अस्माकं मातृभाषा अर्हति। अन्यभाषासु परिशोधनं शक्नुमः, किन्तु नूतनपदसर्जने तेषां शक्तिः नास्ति। आङ्ग्लभाषायाः नूतनपदसर्जने शक्तिरस्ति, किन्तु आङ्ग्लभाषा किं करोति इत्युक्ते शनैः चौर्यं करोति। अहं सर्वेषां पुरतः अहं चौर्यं कृतवान्, नवनीतचौर्यं, किन्तु तत्र तु आङ्ग्लभाषा किं करोति इत्युक्ते स्पेनिश् भाषातः एकं पदं स्वीकरोति, मम पदम् इति वदति। अन्यभाषातः घी इति पदम् अस्माकं भारतदेशतः एव घी इति भवति। अत्र घी इत्यस्य शब्दस्य पदमस्ति वा? कल्चर्ड् बटर् इति वदन्ति।
नास्ति किन्तु हि इत्येव आङ्ग्लपदं कृत्वा उपयुज्यते जनाः। अतः एवं रीत्या चौर्यं कृत्वा पदानि चौर्यं कृत्वा पदस्वीकरण दारिद्र्यं संस्कृतस्य नास्ति। अतः वयं तादृश संस्कृतभाषायाः प्रियाः इति कारणतः वयं पददानं कुर्मः। इदानीमेव भारतभाषायाः 2000 क्रियापदानि मूलधातवः सन्ति। तेषाम् उपपदानि तेषां प्रतिपदानि वयं चिन्तयामः तर्हि कोटिशः पदानि वयं कर्तुं शक्नुमः। अत्र एकः अस्माकं तेलुगुजनः गरिकपाटि नरसिंहराव् इति आगतः लास् एञ्जल्स् इत्यस्य। लास् एञ्जल्स् इत्युक्ते पुनः तत्र वक्तव्यम् अञ्जल्यग्रामः इति। अञ्जलिम् अर्हन्ति इति अञ्जल्यः देवाः। अतः अञ्जल्यानां ग्रामः अञ्जल्यानां नगरम् इति कृत्वा अञ्जल्यनगरम्। एवं रीत्या अहं यद्यत् पश्यामि तत्सर्वमपि एवं कुर्वन् अस्मि इति भवतामपि प्रेरणार्थम् एवं कुर्वन्तु। कृत्वा एकम् आवलिं पदानामपि आवलिं कुर्वन्तु। एवं तत् किमपि स्फुरत् तर्हि नो चेत् अत्र न लब्धमिति चिन्तयन्ति चेत् अहं प्रयत्नं करोमि तत्र पदस्य। अतः तादृश मातृभाषां वयं विस्मरामः। एवं प्रान्तभाषामपि विस्मरामः। एवं प्रान्तभाषां कलुषां कुर्मः। आङ्ग्लपदमिश्रितं यदा कुर्मः तदा प्रान्तभाषाः सर्वाः कलुषिताः भवन्ति। एवमेव संस्कृते अपि यदि वयम् आङ्ग्लभाषा पदानि मिश्रयामः तर्हि तत् असाधु संस्कृतमेव भवति। तत् केवलम् अस्माभिरेव साधनं क्रियते। इदानीम् अहं महोदयं मनीष महोदयं दृष्टवान्। अत्रत्याः किञ्चित् मनीष महोदयस्य विषये प्रेम्णा किञ्चित् हिन्दी भाषया वा आङ्ग्लभाषया भाषितुम् इच्छन्ति, किन्तु मनीष महोदयस्तु संस्कृतेनैव भाषणं करोति तैः सह सर्वैः सह। एवं रीत्या अत्र निष्ठावन्तः अस्मदीयाः सर्वेपि सन्ति। अतः वयं संस्कृते तु कदापि पदं न आङ्ग्लपदं न योजयामः। यदि योजयामः तर्हि किञ्चित् संस्कृतीकृत्य योजयामः इति व्रतं स्वीकुर्मः तर्हि तत् सम्यक् भवति। अत एव अहं मीलदूरम् इति मीलशब्दः अपि वक्तुं शक्यते। मील इत्यर्थे एव आङ्ग्लमीलार्थे मीलशब्दः वक्तुं शक्यते इति चिन्तितवान्। मीलनम् इत्युक्ते नेत्रनिमीलनं। निमीलने एव एक मीलदूरं गच्छति वाहनम्। अत्र तावद् वेगेन गच्छन्ति शतमपि गच्छन्ति खलु। अतः मीलम् इत्युक्ते क्षण एव मीलं। तत् एकनिमेषस्य एकघण्टायाः इदानीम्। अतः एकघण्टायाः षष्टि इति नियमः अस्ति। कुत्रचित् महोदय उक्तवान् षष्टिनियमः कुत्रचित् अस्ति, कुत्रचित् नियमः नास्ति। कुत्रचित् यथेशक्ति 200 घण्टायाः कृते गच्छन्ति इत्यपि वदन्ति, विमानमिव गच्छन्ति। अतः प्रयत्नं कुर्मः। किन्तु वयं निमीलनं कुर्मः तर्हि एकमीलदूरं प्राप्तुं शक्नुमः। एकनिमेषे एकमीलं गन्तुं शक्नुमः इति कारणतः निमेष इति वदन्ति। अस्माकं निमेषः क्षणः अन्यः निमेषः अन्यः। वस्तुतः निमेषक्षणयोर्भेदः नास्ति, किन्तु कालस्य सूचनार्थं किमपि शब्दः अधिकः प्रयोक्तव्यः इति कृत्वा क्षणः इत्युक्ते एकः क्षणः। एतादृशाः षष्टिः भवन्ति तर्हि निमेषः इति वदन्ति। तादृशाः षष्टिः चेत् घण्टा इत्येवं व्यवहारार्थं निमेषशब्दः यः अस्ति निमेषे एव मीलनं भवति इति एवं कृत्वा वयं कुर्मः तर्हि स्वर्गमपि गन्तुं शक्नुमः। द्वयमपि स्वर्गपर्यन्तमपि गन्तुं शक्नुमः यदि तादृशवेगं धारयामः तर्हि। अतः यदि वयं नियन्त्रिताः गच्छामः तर्हि नेत्रम् उन्मीलनं कृत्वा पुनः निमीलनसमये एव तावत् दूरं गन्तुं शक्नुमः। यदि सम्पूर्णनिमीलनं कुर्मः तर्हि स्वर्गमपि प्राप्तुं शक्नुमः। तादृशवेगेन धैर्येण चालयन्ति प्राणभयमपि त्यक्त्वा अत्र यानं चालयन्ति इत्युक्ते तथा चालनं कर्तव्यम्। अतः तथा शक्तिं कुर्वन्ति। शब्दप्रयोगे भयं न कर्तव्यमिति तदर्थं वदामि। एवं रीत्या मातृभाषाविषये अपि श्रद्धा आवश्यकी। एवं अन्य हिन्दी भाषाविषये अपि
यदि विभिन्नभाषाजनाः यदा मिलामः तदा हिन्दीभाषा अपि अस्माकम् आवश्यकी भवति, किन्तु आवश्यकी वा नावश्यकी वा अवश्यं यन्त्राणाम् उपयोगार्थं भाषा आवश्यकी वा? किमर्थमहम् आवश्यकी वा नावश्यकी वा इति चिन्तयामि इत्युक्ते भारतदेशचिन्तनया अहं चिन्तयामि। मम सङ्गणकम् आवश्यकं, सङ्गणकस्य कृते आङ्ग्लभाषा ज्ञानम् आवश्यकमिति जनाः चिन्तयन्ति। एवं मम चलवाणी द्रष्टव्या इत्युक्ते आङ्ग्लभाषा ज्ञानम् आवश्यकं। मम उद्योगः इत्युक्ते भारते देशे उद्योगः न, भारते देशे वृत्तिर्न, अमेरिकायामेव चेत् वृत्तिः इति भारतीयजनाः चिन्तयन्तः सन्ति। अतः तत्र बाल्यप्रभृति आङ्ग्लमाध्यमेनैव पठन्ति, पुनः अमेरिकां गन्तुं पुनः शिक्षणं प्राप्नुवन्ति, एकमासशिक्षणं। तादृशप्रेम वयम् आत्मीयत्वं सम्पादितवन्तः, किन्तु कापि भाषा जीवनं न ददाति। अत्र आगत्यापि बहवः महिलाः सन्ति, पुत्रीणां मातरः महिलाः पुत्र्याः प्रसवार्थं स्नुषायाः दर्शनार्थं पुत्र्याः दर्शनार्थं मातरः आगच्छन्ति। ताः आङ्ग्लं किमपि न जानन्ति, ताः आगच्छन्ति, सम्यक् जीवनं कुर्वन्ति, पुत्री वा पुत्रो वा भोजनं ददाति, पुनः कार्यानन्तरं गच्छन्ति। अतः भोजनार्थं जीवनार्थं भाषा इति एका भावना दोषकरी भावना। तद् यत्र क्वापि भवतु, भाषा जीवनकरी न भवति, भाषा मतकरी अपि न भवति। यदि भाषा मतकरी इति चिन्तयामः तर्हि अनावश्यकमतविद्वेषान् वयं साधयामः। अतः उर्दूभाषाद्वेषं वयं न कुर्मः, आङ्ग्लभाषाद्वेषमपि वयं न कुर्मः, संस्कृतभाषाद्वेषमपि ते किमर्थं कुर्युः? अतः तेपि यथा द्वेषं न कुर्वन्ति तथा वयं प्रयत्नं कर्तुम् अर्हाः। अतः तेषां कृते एतदेव वक्तव्यं, भाषा व्यवहारार्थम् एकं, द्वितीयं न, भाषा संस्कृत्यर्थं प्रथमं, व्यवहारार्थम् इति द्वितीयं। संस्कृतिरक्षणार्थमेव भाषा। अतः संस्कृतिः नास्ति तर्हि भाषा न भवति। अत एव अहम् उक्तवान् मातृभाषाविषये, स्वेच्छाभावसमादर, स्वेच्छया भाषणं कर्तुं न शक्नोति। इदानीं वयम् अस्माकं बालकान्, बालिकाः अपि वा शिशून् वयं प्रेरयामः, बलात् प्रेरयामः। वदतु वदतु, माता वदति, भवती न, अन्या माता वदति, आङ्ग्लभाषया वदतु, नो चेत् भोजनं न भवति इत्येवं निन्दां करोति। माता एव निन्दां करोति, अध्यापिका किमर्थं निन्दां न करोति, अध्यापिका किमर्थं न ताडयति? अतः अध्यापिकाः ताडयन्ति इति चिन्तयामः, किन्तु माता एव न इच्छति। विशेषेण अत्र मातरः अपि न इच्छन्ति। गृहे संस्कृतं वा, गृहे तेलुगु वा, गृहे कर्णाटकं वा, गृहे पञ्जाब भाषां वा भाषितुं न इच्छन्ति। एवं मित्राणि मिलन्ति तर्हि अपि आङ्ग्लभाषा मिश्रितं मेलयन्ति। किमर्थं तथा मिश्रितमेलनम्? अतः उत्तम गुर्जरभाषया गुर्जरजनाः भाषणं कुर्युः, उत्तम पञ्जाब भाषया पञ्जाबजनाः भाषणं कुर्युः, उत्तम तेलुगु भाषया तेलुगुजनाः भाषणं कुर्युः, उत्तम कर्णाटकया भाषया कर्णाटकजनाः भाषणं कुर्युः। आङ्ग्लपदप्रयोगः न कर्तव्यः। एकस्यां भाषायाम् अन्यभाषा साङ्कर्यं क्रियते तर्हि एतद् गौरवमिति चिन्तयन्ति जनाः। अतः गौरवं किमित्युक्ते, यत्र नूतनपदानां सृष्टिं कर्तुं शक्तिरस्ति तस्यां गौरवं वयं कुर्मः। पूर्वपुण्यविशेषात् वयं संस्कृतप्रीतिमन्तः, संस्कृतभाषायाम् एकस्यां तादृशी शक्तिः अस्ति। एवं भाषा बहु पुरातनकालतः एतावत्पर्यन्तमपि रक्षिता अपि अस्ति, परिवर्तनं नास्ति। अतः स्वेच्छाभावसमादरा एतादृशी सुहृदयाविष्कारसम्भूतिः, सम्यक् हृदयस्य आविष्कारमपि कर्तुं वयं शक्नुमः। भावप्रकटनार्थं स्वेच्छां कर्तुं शक्नुमः। पारम्पर्यवसुन्धरा, परम्परा रक्षणं करणीयम् इत्युक्ते भाषा एव मुख्यं साधनं भवति। पारम्पर्यं नो चेत् पारम्पर्यं किमर्थं भाषा रक्षणम् इत्युक्ते, एकः तिरुमलतिरुपतिदेवस्थानस्य अध्यक्षः एकवारम् उक्तवान्, सः वस्तुतः नास्तिकः, किन्तु वेदं सः नास्तिकमेव तं तिरुमलतिरुपतिदेवस्थानस्य अध्यक्षं, पालकवर्ग अध्यक्षं कृतवन्तः राजशेखर रेड्डी इति क्रैस्तवस्य परिपालनसमये। सः करुणाकर रेड्डी महोदयः एकस्यां वेदसभा समये सः उक्तवान्,
अस्माकं पूर्वजाः एकं सत्यम् उक्तवान् सः अस्माकं पूर्वजाः किमर्थं वेदस्य रक्षणं संस्कृतस्य रक्षणं कुर्वन्ति इत्युक्ते पूर्वभाषारक्षणार्थम् इत्युक्तवान् सः आधुनिकभाषारक्षणं आधुनिकभाषा इत्युक्ते किम् अव्याकरणभाषारक्षणम् आधुनिकभाषारक्षणं भाषा इत्युक्ते भाषायाः निरन्तरं भाषणेन व्याकरणे अश्रद्धा भवति यदा अश्रद्धा व्याकरणे भवति तदा भाषा नष्टा भवति अतः अश्रद्धा व्याकरणे यदि क्रियते अस्माकं मातृभाषाः सर्वाः नष्टाः भवन्त्यः सन्ति अतः मातृभाषा नष्टा भवति इति कारणतः मातृभाषाणां रक्षणार्थम् अस्माभिः व्याकरणमपि किञ्चित् अवश्यं चिन्तनीयं नो चेत् भाषारक्षणं भवति अत एव संस्कृतभाषायां केवलं संस्कृतभाषायां व्याकरणम् अनिवार्यं न पठामः तर्हि नूतनप्राकृतभाषा भवति प्रकृत्या भाषायाः लक्षणं किमित्युक्ते केचन वदन्ति संस्कृतमपि न प्राकृतभाषा एव मूलं तदनन्तरं संस्कारेण संस्कृतभाषा जाता इति वदन्ति तथा न संस्कृतं सहजं वैदिकम् एवं मूलं संस्कृतं किन्तु भाषणेन तस्याः व्याकरणनियमाः नश्यन्ति अत एव प्राकृतभाषा भवति प्रकृत्या परिवर्तनं भवति इति कृत्वा प्राकृतिकभाषा अतः प्राकृतिकभाषायाम् एवं परिवर्तनं जायते इति कृत्वा वयं प्रकृतिभाषा विषये वयम् आदरं न कुर्मः प्रकृतिभाषा इत्युक्ते व्याकरणस्य त्यागः अतः केवलं संस्कृतभाषायाः एकस्याः एव पुनः पुनः प्रकृतिरक्षणार्थम् एकवारम् इन्द्रः प्रयत्नं कृतवान् एकवारं चन्द्रः प्रयत्नं कृतवान् एकः अन्यान्यः प्रयत्नं कृतवान् एवं रीत्या पाणिनिः अन्तिमप्रयत्नं कृतवान् पाणिनिविषये वयम् अत्यन्तम् आग्रहवन्तः तदपेक्षया कात्यायनविषये आग्रहवन्तः तदपेक्षया पतञ्जलिविषये इतोपि वयं प्रामाण्यवन्तः अतः वयं भाषां रक्षामः अतः पतञ्जलि महर्षौ गौरवेण वयं भाषां रक्षामहे अतः तादृशभाषा एषा विश्वे एकैव भाषा आङ्ग्लभाषायाः अक्षरेषु दोषः ए इति लिखन्ति तत् कदाचित् ए इति वदन्ति कदाचित् आ इति वदन्ति व्यवस्था नास्ति ई इति लिखन्ति कदाचित् ए इति वदन्ति कदाचित् ई इति वदन्ति किमर्थं वदन्ति इति वयं न जानीमः एवं पदेष्वपि तथा अस्ति कदाचित् पुट् इति वदन्ति कदाचित् बट् इति वदन्ति लेखनं समापनं कुर्वन्ति वाक्येष्वपि तथा अस्माकं वाक्येषु तथा न भवति विभक्तियुक्तं पदं भवति विभक्तिरहितं पदं यत्र वाक्ये भवति तत् प्रामाणिकं न भवति अतः विभक्तिसहितं पदमेव तत् प्रामाणिकत्वं सूचयति एवम् अन्यदपि इदानीं पूर्वभाषा भिन्ना इदानीन्तनभाषा भिन्ना सङ्गणकभाषा अपि भिन्ना यु इत्युक्ते वै वो यु नष्टम् इदानीं केवलं युकारः एव आर् इत्युक्ते ए आर् इ नष्टम् इदानीं केवलम् आर् अस्ति एवं रीत्या बहुभाषा विनाशनं वयं कृतवन्तः अतः एवं रीत्या यत्र निरन्तरं विनाशनं भवति सा भाषा जीवनदात्री इति कथं वयं वदामः अतः भाषा जीवनदात्री इति कदापि न वक्तव्या आङ्ग्लभाषा जीवनदात्री इति भारतीयबुद्धिः भवद्भिस्तु न कर्तव्या इति अहं चिन्तयामि भवतां प्राच्यभाषाविषये बुद्धिः अधिकं वर्धताम् इति अहम् आशयासे एवं पारम्पर्यवसुन्धरा एतावत् अहं किमर्थं वदामि इत्युक्ते पारम्पर्य पूर्व ऋषीणां या भाषा तां वयं जानीमः इदानीं धैर्येण अतः एव महोदयः ऋग्वेदस्य विषये परिश्रमं कुर्वन् अस्ति श्रवणसंस्कारार्थं प्रयत्नं कुर्वन् अस्ति एवं श्रवणमेव न अर्थचिन्तनमपि भवान् करोति इति मन्ये अतः तथा करोति तर्हि उत्तमं भवति अतः पूर्व ऋषीणां भावः अस्माभिः ज्ञातव्यः इदानीं वयं विस्मृतवन्तः इति कृत्वा बहु विज्ञानं नष्टं लुप्तम् अतः पाश्चात्यविज्ञानमेव मुख्यमिति चिन्तितवन्तः यत्र विज्ञानं भवति तदेव श्रेयः इति चिन्तयामः किन्तु पूर्वकाले तु प्रायशः 2000 वर्षपूर्वं वा नो चेत् 1500 वा सर्वसंस्कृतीनां सर्वसंस्काराणां मूलं भारतदेशे एव आसीत् अन्ये सर्वेपि जनाः ततः एव विज्ञानं प्राप्य
तद्विज्ञानं वर्धितवन्तः, अतः वयम् इतरत्र विज्ञानमस्ति इति वयं पश्यामः। किन्तु प्रामाणिकं विज्ञानं पूर्व ऋषीणां विज्ञानमेव आसीत् इति वयं चरित्रद्वारा वयं ज्ञातुं शक्नुमः। अतः पारम्पर्य वसुन्धरा सः उक्तवान् प्राचीन ऋषीणाम् अभिप्राय प्रकटनार्थं वेदरक्षा इति सः उक्तवान्। वेदस्य किमर्थं रक्षणं करणीयम् इत्युक्ते सः तथा आलोचितवान्। तद् उत्तमम् आलोचनमिति मम स्फुरितम्। अतः नास्तिकसकाशादपि तं विषयमहम् अविस्मृत्य चिन्तनं करोमि। अतः पूर्व इत्युक्ते पूर्व ऋषीणां भावज्ञानार्थमेव संस्कृतेन भाषणं कर्तव्यम्। अतः तदर्थमेव अस्माकम् एवं जागरणमपि पुनः पुनः आवश्यकं। सुममता सन्धारणा अय आश्रय। सुममता, सम्यक् ममता आवश्यकी इत्युक्ते स्वार्थतां विना ममताकरणमेव उत्तम ममता। ममता द्विविधा भवति। केवलं ममतां चिन्तयामः, अत्र अमेरिका जनाः केचन ममतया वर्धयन्ति, नो चेत् ते दूरे भवन्ति इति भयेन। अतः पुत्रं बहु शासितुं न शक्नुवन्ति। भारतदेशे चेत् शासितुं शक्नुवन्ति, अत्र शासितुं न शक्नुवन्ति। तत्र कारणं पुत्रं वा पुत्रीं वा शासितुं न शक्नुवन्ति। किञ्चित् कश्चन कोपः भवति तर्हि पलायनं कुर्यात्, सर्वकारः अहं पालयामि इति स्वीकरोति। एतादृशमन्त्रमपि अध्यापकाः अपि वदन्ति, भवन्माता कदाचित् कुपितवती वा इति पृच्छन्ति इत्यपि अहं श्रुतवान्। एवं माता कदाचित् कुप्यति वा, पिता कदाचित् कुप्यति वा, वदतु। यदि कुपिताः भवन्ति तर्हि सूचयन्तु, अत्र दूरवाणीमिति दूरवाणीसङ्ख्यामपि ददति। सत्यं वा न? सत्यम्। अतः बहु भयेन पालयन्ति। संस्कृतितः दूरे भवति वा एषः बालकः, कथं मया वक्तव्यं, कथं वा एतस्य संस्कृतिः रक्षणीया इति बहु जागरूकतया, बहु प्रेमपुरस्सरं सहनं कुर्वन्तः, वहनं कुर्वन्तः, चुम्बनं कुर्वन्तः रक्षन्तः सन्ति पुत्रान् एवं संस्कृतिं च। अतः एतादृश जीवनं कियत् कष्टजीवनम्। अतः सुममताविष्कार तस्य एकमेव साधनं, गृहे आङ्ग्लं वयं त्यजामः तर्हि अस्माकं ममता संस्कृतभाषाद्वारा ममता जायते, अथवा प्रान्तीय मातृभाषाद्वारापि ममता वृद्धिर्भवति। यदि ममता वृद्धिः आङ्ग्लभाषया यदि अधिकं शृण्वन्ति आङ्ग्लभाषाम्, आङ्ग्लभाषा अधिकं न श्रावणीया। नाम 6 घण्टाः पाठयन्ति पाठशालासु, 6 घण्टाः वा न्यूनातिन्यूनम् 8 घण्टाः, 6 घण्टाः। वयं द्विगुणं तेलुगुभाषणम् अत्र गृहे कुर्मः, हिन्दीभाषणं गृहे कुर्मः, संस्कृतभाषणं गृहे कुर्मः चेत् वयं कुर्मः। कुरु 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 इति न वदामः। कुरु कुरु इत्युक्ते भेदः भवति। न कुरु इति कृत्वा एव वयं कारयामः। एवं रीत्या तथा उपायः अपि अस्माभिः साधनीयः भवति। अतः सुममताविष्कार सन्धारण अय आशय। अयः शुभावहो विधिः इत्यस्ति। अयः नाम शुभविधिः। अतः सुममता सन्धारण अय आश्रय। प्राचां मूलनिधिः। प्राचां सर्वेषामपि मूलनिधिः संस्कृतभाषा। सुसंस्कृतिधरा, सुसंस्कृतिं धारयति इति सुसंस्कृतिधरा एषा। संस्कृतिः भाषाद्वारा एव भवति। वयम् अनिवार्यम् इदानीं भारतदेशे वयं सर्वेपि गच्छामः, किन्तु वेषं तु न त्यजामः। महोदयः बलात् वेषं धृतवान्, एतद् वेषं धारयामि वा अन्य वेषं धारयामि वा इति उक्तवान् सः। भवतः इष्टमिति अहम् उक्तवान्, तथापि सः अर्धं धृतवान् इत्युक्त्वा पूर्णं धारयतु इति उक्तवान्। किन्तु एतद् वेषम् अत्र आगत्य न धृतवन्तः, भारतदेशे एव एतद् वेषं धृत्वा अत्र आगतवन्तः। एतत् वयं वेषेण भाषा किं करोति इत्युक्ते, भाषा अस्माकं वेषं परिवर्तयतु इति न वदति, किन्तु भाषां यदि वयं मूर्धनि स्थापयामः, मूर्धनि सरस्वतीमिव भाषां, भाषा इत्युक्ते सरस्वती, ब्राह्मी तु भारती भाषा, गीर् वाग् वाणी सरस्वती, संस्कृत सरस्वती एव भाषा, किन्तु तां त्यक्तवन्तः इति कृत्वा भाषा इत्युक्ते इदानीम् आङ्ग्लभाषा एव भवति। आङ्ग्लभाषां शिरसि स्थापयामः तर्हि अनिवार्यं तत् संस्कृतिम् अस्माकं बोधयति।
अतः अस्माभिः वेषः न धृतः, वयं भाषाधारं कृतवन्तः मर्यादया। भवन्तः आङ्ग्लजनाः खलु, भवतां भाषया अहं भाषणं कर्तुं शक्नोमि वा इति विनयं प्रदर्श्य तत्र भाषाशिक्षणं प्राप्तवन्तः अस्माकं पूर्वजाः। अतः अस्माकं पूर्वजाः एवं विनयं प्राप्य शिक्षितवन्तः इति कृत्वा वयमपि विनयं प्राप्य शिक्षितवन्तः। शनैः अधिकारः आगतः तेषां। यदि प्रथममेव नाम अस्माकम् अतिथिमर्यादा देशः, अतिथीनां मर्यादां करोति, अतिथीनां भाषया भाषणं कर्तव्यमिति अस्माकं मर्यादा। अतः अस्माकं भाषां सम्पूर्णतया त्यक्तवन्तः। इदानीं तादृशी दुर्दशा आगता। अतः तथा मर्यादा इति कृत्वा अतिथीनां गौरवं दातव्यमिति मत्वा वयम् अन्यभाषां स्वीकृतवन्तः। तथापि अस्माकं संस्कृतिः भाषा एव करोति। अनिवार्यतया वयं भाषा आलापं कुर्मः, सा भाषा अस्माकं पाठयति, भाषा दर्शयति, भाषिजनान् दर्शयति, भाषा भाषिजनान् श्रावयति भाषा। अतः शृणुमः श्रवणं विना भाषाज्ञानं न भवति खलु। श्रवणं सम्भाषणं संस्कृते निरन्तरं, छात्रैः सह मित्रैः सह सर्वैः सह सर्वदापि। अतः श्रवणम् इति यः संस्कारः अस्ति सः पश्यतु, तेषां मुखं पश्यतु, तेषाम् अन्तर्हृदयं पश्यतु। अन्तर्हृदयं न ज्ञायते तर्हि तदीयपुस्तकं पश्यतु इति दर्शयति, तदीयफलकं पश्यतु इति दर्शयति। समयः अभवत् इति भवती सूचयति, अतः अहं जानामि। अतः एवं रीत्या भाषा मूलं करोति तथा। अतः सुसंस्कृतिधरा। यदि संस्कृतभाषणं कुर्मः, संस्कृतं कुत्र अस्ति, संस्कृतं कथमस्ति, संस्कृते किमस्ति, संस्कृतविज्ञानं किम् इति अन्वेषणं भवति। नो चेत् आङ्ग्लद्वारा वयं जानीमः तर्हि विज्ञानं कुत्र अस्ति इत्युक्ते आङ्ग्लं। विज्ञानस्य आङ्ग्लस्य सम्बन्धो नास्ति। शोधकस्य शोधनबुद्धिर्भवेत्, शोधनबुद्धिः भाषायां न भवति, जीवनमपि भाषायां न भवति। बहवः मूकाः सन्ति, बहवः मूर्खाः अपि सन्ति। मूकानामपि जीवनं भवति, मूर्खाणामपि जीवनं भवति। वयं बुद्धिमन्तः इति कृत्वा अत्र देशम् आगतवन्तः, आगत्य वयं जीवनं भवति इति वयं चिन्तितवन्तः, किन्तु बहवः बुद्धिरहिताः अपि भारते देशेपि जीवनं कुर्वन्ति। अत्रापि बहवः बुद्धिरहिताः केवलं पानं कृत्वा, भावनं नास्ति, भाषणं नास्ति, गृहे एकाकिनः तिष्ठन्ति, प्रभूतं धनं भवति, पुनः यदा यदा स्मर्यते तदा पानं कुर्वन्ति, यदा खादन्ति पुनः निद्रां कुर्वन्ति, एवमेव जीवनं कुर्वन्ति। पापभवने, पापनगरे, एवं रीत्या तथा कुर्वन्तः अपि जीवनं कुर्वन्ति। भाषा नास्ति तेषां, मूकाः अपि तथा कुर्वन्ति। अतः भाषा जीवनं न ददाति, केवलं श्रमः जीवनं ददाति। किमर्थमत्र अधिकवेतनं ददाति इत्युक्ते सुदूरं गत्वा आगमनं कुर्वन्ति इति कृत्वा भवतां वेतनं ददाति। अतः जीवनं ददति इति न चिन्तनीयं। वयं सुदूरं परिश्रमं भारतदेशात् दूरम् आगत्य वयं कार्यं कुर्मः इति कृत्वा एव अधिकं धनम् अत्र प्राप्नुवन्ति। एतत् भ्रमं प्राप्य भारतजनाः चिन्तयन्ति, ओहो अधिकधनं, ममापि धनम् आवश्यकं, धनमेव मुख्यं, धर्मः न मुख्यः इति वयं चिन्तयामः। किन्तु अत्र आगत्य वयं धर्ममेव चिन्तनं कर्तुं वयं समर्थाः, अर्हतावन्तः इदानीं जाताः। अतः एतादृश संस्कृतभारती तत्र बहु अस्माकम् आदरं कृतवती, करोति। सुसंस्कृतिधरा, विज्ञानमूल आलप, प्राचां शीलनिधिः। संस्कृतं मातृभाषा किं शीलं शिक्षयति। शीलं नाम व्यवहारः, शीलं नाम धर्माचरणं, शीलं नाम आचारसम्प्रदाय ज्ञानम् इत्यर्थः। अतः प्राचीनानां शीलम् अस्माकं कृते कल्पयति। अतः तादृशी धरा, एतादृशी एषा भाषा एव धरा, आधारः इत्यर्थः। एवं सुसंस्कृतिधरा विज्ञानमूल आलप, विज्ञानमूलम् आलपनम् अत्र भवति। अतः विज्ञानमूल आलपं करोति, विज्ञानमूलं ददाति अस्माकं कृते। अतः विज्ञानमूल आलप। स्पष्टज्ञानविधिः, स्पष्टं ज्ञानं प्राप्तुं
अस्माकम् एकः नियमः अस्ति, मातृभाषया एव बोधनं कर्तव्यम् इति। अतः स्पष्टज्ञानविधिः मुदां प्रतिकृतिः। अस्माकम् आनन्दः अस्ति शरीरे, अन्तः भवति आनन्दः, तत् कथं प्रकटयामः? प्रकटयितुम् अन्यत् साधनं नास्ति। अतः यदा आनन्दः अधिकः भवति ध्वनिः उत्पद्यते। परा पश्यन्ति मध्यमा वैखरी इति अस्माकं प्राचीनाः वदन्ति। वयम् एकं परमतत्त्वं पश्यामः, किमपि वक्तुं न शक्नुमः। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह। वयं सुन्दरं दृश्यम् अनुभवामः, केवलं वर्णयितुं न शक्नुमः। इदानीम् अहं लम्बोदरपर्वतं दृष्ट्वा आगतवान्, वर्णयितुं न शक्तः। एवं स्वर्णद्वारं दृष्टवान् अहं, वर्णयितुं न शक्तः। एवं ततः एकम् उद्यानवनं, रक्तोद्यानम् अपि अहं दृष्टवान्, तदपि वर्णयितुं न शक्तः। किं भवति? आनन्द एव, आनन्दस्य वर्णनं न भवति। अतः पराभाषा इति एका वर्तते, सा साक्षात् परभाषा। अनन्तरं पश्यन्ती भाषा भवति। व्यवहारार्थं यदा परामेव ध्यायामः अस्माकं सर्वत्र आनन्दः भवति। संस्कृतभाषा तथा परारूपा अस्ति। अनन्तरं परा पश्यन्ती भवति। पश्यन्ती इत्युक्ते स्वपरभेदः यदा जायते तदा पश्यन्ती भवति। यदा स्वानन्दम् अनुभवामः तदा वचनं नास्ति। निद्रायां भाषणं कुर्मः वा? निद्रायां भाषणं न कुर्मः। कारणं किम्? आनन्दम् अनुभवामः, अनुभवकाले तस्य प्रकटनं न भवति। अनन्तरं प्रकटनं कर्तव्यम्। अनन्तरं किञ्चिदेव प्रकटयितुं शक्नुमः। तत् प्रकटनार्थं सर्वभावाः पर्याप्ताः न भवन्ति। अतः प्रथमं भावरूप एव। भावः सर्वोऽपि भवति, वक्तुं न शक्यते। तत्र अन्तर्गुडगुडायते, बहिर्वक्तुं न शक्यते इत्यस्ति। अन्तर्गुडगुड इति जानन्ति वा? गुडगुड इत्युक्ते किमपि वक्तव्यम्, अत्र जनाः अधिकम् एवमेव कुर्वन्ति इत्युक्ते तदेव गुडगुड। मम महती अस्ति इति किमस्ति इति न ज्ञायते, किन्तु तस्य अभिनयं प्रयत्नं सर्वेपि सम्भावयन्ति। अतः अन्तर्गुडगुडायते, बहिर्वक्तुं न शक्यते। तद्भावः। अतः पश्यन्ती वाक् भवति। तत् अस्माकं द्वितीय वाक्, तत् नाभ्यामेव भवति भावः। अतः एव भावः प्रकटनार्थं यदा क्रियते, एतत् सामगायन्नास्ते हावु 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 अहमन्नमहमन्नमहमन्नम् अहमन्नादो ओ किम्? केवलम् आनन्दः। ध्वनिः भवति। तृतीया भाषा ध्वनिमयी भाषा। ध्वनिमय्या भाषया सर्वेपि जीवनं कुर्वन्त्येव। पशवः भाषा अस्ति वा? पशूनां भाषा कापि नास्ति, ध्वनिरस्ति। कृमिकीटकादीनां भाषा अस्ति वा? ध्वनिः अस्ति। मौनजीविनः अपि बहवः सन्ति, अस्माभिः न श्रूयते, तैः श्रूयते, वयं न जानीमः। अतः तद्भाषाम् अत्र आगच्छतु इति पिपीलिका आह्वयति, 100 पिपीलिकाः तत्र आगच्छन्ति। कथम् आह्वयति इति वयं न जानीमः। अतः आह्वयति, किन्तु तां भाषां वयं श्रोतुमेव न शक्नुमः। तथा सूक्ष्मभाषा अपि अस्ति। अतः यदा आनन्दः अधिकः भवति तदा ध्वनिर्भवति, तदनन्तरं अ भवति, तदनन्तरं उ इति भवति, तदनन्तरं भवति, ओम आकारः, ओम शब्दः भवति। अत एव ओंकारश्च अथ शब्दश्च द्वावेतौ ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तेन माङ्गलिकौ विभीति इति ओंकारम् अथ इति कारमपि उत्तमम् इति चिन्तयन्ति। अतः अथ इति शब्द एव प्रथमम् इत्यत्र किं निरूपणम् इत्युक्ते, तेलुगुजनाः सर्वेपि अत्ता अत्ता इति वदन्ति। शिशूनां कृते प्रथमभाषणम् अम्मा अम्मा इति न शिक्षयन्ति, अत्ता अत्ता इति शिक्षयन्ति। अत्ता इत्युक्ते अत्ता न अथ, उच्चारणदोषेण अत्ता इति वदन्ति, किन्तु अथ शब्दस्यैव प्रारम्भं कुर्वन्ति मातरः। अम् इति शब्देन प्रारम्भं न कुर्वन्ति। अम्मा इति शब्दः आदौ न बोधनीयः इत्यपि एकः सिद्धान्तः अस्ति। स्वयमेव अम्मा इति वदति, किन्तु श्रुत्वा किन्तु प्रयत्नस्तु अत्ता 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 इति। एवं रीत्या अत्र तकारः शीघ्रं भवति इति कृत्वा अथ शब्दः
ओंकारः आ उ मा इत्यक्षरम् इति मकारः, एवम् आ इति उकारः, उ इति एवम् अक्षरत्रयं ज्ञायते। अतः ओम इति अस्मदीयाः परिशोधनं कृतवन्तः। ओंकारश्च अर्थशब्दश्च द्वावेतौ ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तेन माङ्गलिकौ उभौ इति। अतः तादृश अर्थशब्दः एवम् अस्माकम् आनन्दं जनयति। एवम् अत्र एवमेव वदामि तर्हि मुदां प्रतिकृतिः। एतावता किमर्थम् उक्तवान् इत्युक्ते आनन्दस्य प्रकटनमेव भाषा। अस्माकं वस्तुतः स्वरूपं किम् इत्युक्ते आनन्दं स्वरूपम्। आनन्दम् आनन्दं ब्रह्मेति व्यजानात् आनन्दाध्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्ति अभिसंविशन्ति इति। तस्य आनन्दस्य प्रकटनं कर्तव्यं, प्रकटनमेव भाषा। अतः भाषा अपि ब्राह्मी तु भारती भाषा गीर् वाग् वाणी सरस्वती इति वयं वाचां भाषाम् इत्यपि वदामः। वाचां देवीं गिरां देवीं वयम् एवं वदामः। अतः तत् एवं कृतमिति कृत्वा समापयामि। लघु बहु परिश्रमं कृत्वा एकमेव श्लोकं पठितवान्, समयो नास्ति। एवं 5 श्लोकाः सन्ति मातृभाषा किमर्थं हिता इति विषये। अतः एतदेव प्रथम सर्वं समाप्तम्। इदानीं केवलं श्रावयामि। एतादृश गीतमेकम् अस्ति, किन्तु अहम् अनुगीतमेकं मया अद्यैव आगमनसमये महोदयः पृष्टवान्, तदर्थं गीतं गापितवान्। मातृभाषा संस्कृतं मातृमाता संस्कृतं मातृभाषा संस्कृतं मातृमाता संस्कृतं। यदि मातृभाषा अस्माकं प्रान्तीयभाषा इति मन्यते तर्हि तस्याः माता संस्कृतम्। अतः मातृभाषा संस्कृतं मातृमाता संस्कृतं मातृभाषा संस्कृतं मातृमाता संस्कृतं वेदभाषा संस्कृतं। वेदं परिवर्तयामः, देवभाषा संस्कृतं वेदभाषा संस्कृतं देवभाषा संस्कृतं प्रकृतिभाषा संस्कृतं पात्रभाषा संस्कृतं प्रकृतिभाषा संस्कृतं पात्रभाषा संस्कृतं ममतु भाषा संस्कृतं नमत भाषा संस्कृतं ममतु भाषा संस्कृतं नमत भाषा संस्कृतं नमत भाषा संस्कृतं नमत भाषा संस्कृतं परा भाषा संस्कृतं पुरा भाषा संस्कृतं परा भाषा संस्कृतं पुरा भाषा संस्कृतं वरा भाषा संस्कृतं धरा भाषा संस्कृतं वरा भाषा संस्कृतं धरा भाषा संस्कृतं मातृभाषा संस्कृतं मातृमाता संस्कृतं मातृभाषा संस्कृतं मातृमाता संस्कृतं तुरीया वाक् संस्कृतं तुरीया वाक् संस्कृतं पुरीया दृक् संस्कृतं तुरीया वाक् संस्कृतं पुरीया दृक् संस्कृतं मातृभाषा संस्कृतं मातृमाता संस्कृतं धर्मभाषा संस्कृतं मर्मभाषा संस्कृतं धर्मभाषा संस्कृतं मर्मभाषा संस्कृतम्। अस्माकम् अक्षराणां विविध संख्यानामपि भिन्न पदानि सन्ति। जय इत्युक्ते 18 इत्यर्थः। जय ततो जयमुदीरयेदिति महाभारतस्य यकार याद्यष्टौ तत् किं कादिनव टादिनव पादिपञ्च याद्यष्ट इत्येका भाषा अस्ति। अतः तादृशी अपि भाषा नाम संख्याः अपि भाषया उक्तवन्तः। अतः एवं रीत्या
धर्म भाषा संस्कृतं मर्म भाषा संस्कृतं धर्म भाषा संस्कृतं मर्म भाषा संस्कृतं कर्म भाषा संस्कृतं शर्म भाषा संस्कृतं कर्म भाषा संस्कृतं शर्म भाषा संस्कृतं मातृभाषा संस्कृतं मातृमाता संस्कृतं संस्कृतिश्री संस्कृतं संस्कृतश्री संस्कृतं संस्कृतिश्री संस्कृतं संस्कृतश्री संस्कृतं भारती श्री संस्कृतं भारती श्री संस्कृतं भारतश्री संस्कृतं भारती श्री संस्कृतम् अकृतकागीः संस्कृतम् अकृतकागीः संस्कृतं केनापि भाषा अस्माभिः निर्मिता भाषा न अकृतकागीः संस्कृतम् अविकृताधीः संस्कृतम् अकृतकागीः संस्कृतम् अविकृताधीः संस्कृतं दुःखहरणं संस्कृतं सुखादरणं संस्कृतं दुःखहरणं संस्कृतं सुखादरणं संस्कृतं शीलभाषा संस्कृतं शालभाषा संस्कृतं शीलभाषा संस्कृतं शालभाषा संस्कृतं सकलभाषा संस्कृतं सुकलभाषा संस्कृतं सकलभाषा संस्कृतं सुकलभाषा संस्कृतं कला इत्युक्ते मधुरं इत्यर्थः सकलभाषा संस्कृतं सुकलभाषा संस्कृतं सकलभाषा संस्कृतं सुकलभाषा संस्कृतं सरसभाषा संस्कृतं सुरसभाषा संस्कृतं सरसभाषा संस्कृतं सुरसभाषा संस्कृतं सुरस इति किं भवति सुरसा नागमाता अतः नागमातुः पुत्राः सर्वेपि सुरसाः एव तेषां विषं नास्ति अतः सरसभाषा संस्कृतं सुरसभाषा संस्कृतं मधुरभाषा संस्कृतं सुधुरभाषा संस्कृतं मधुरं सुधुरं किं सुष्ठु धुरा यस्याम् अस्ति भारः भारवेरर्थ गौरवम् अतः सुधुरभाषा संस्कृतं मधुरभाषा संस्कृतं सुधुरभाषा संस्कृतं सुधारयितुं योग्यमपि भाषा इति हिंदी भाषा सुधारभाषा संस्कृतम् इत्यपि वक्तुं शक्यते सरलभाषा संस्कृतं सुरलभाषा संस्कृतं सरलभाषा संस्कृतं सुरलभाषा संस्कृतं सुरलपदं स्वीकृत्य तेलुगु पदमिति तेलुगु जनाः आनन्दं प्राप्नुवन्ति सुरला नाम देवानाम् इत्यर्थः देवानां भाषा इति किन्तु अहं वदामि सुरान् लाति गृह्णाति इति सरलभाषा अतः तेलुगु पदं न तत् सुरान् लाति गृह्णाति इति सरलभाषा अतः भाषा में संस्कृतं भूषा में संस्कृतम् इति एकं गीतम् अहं पूर्वं रचितवान् तत्र देशो में संस्कृतं वेशो में हिंदी भाषावत् भवति तत्र देशो में संस्कृतं वेशो में संस्कृतम् इति एवम् अन्यदपि एवम् इदानीं तस्य मास्तु प्रसक्तिः सुरलभाषा संस्कृतं सरलभाषा संस्कृतं सारभाषा संस्कृतं नारभाषा संस्कृतं नारं नाम नराणाम् इदं नारं नारभाषा संस्कृतं सारवती भाषा सारी भाषा संस्कृत सारी सारी इति वदन्ति खलु तत् संस्कृतं सारी इत्युक्ते सर्वत्र सारी सरति इति कृत्वा सारी अन्यत् किमपि वदतु किन्तु सारी सारी इति वदन्ति अतः तत् सारी सारी इति अधिकं मास्तु प्रसारी संस्कृतं भाषां कुर्मः इति अतः सारी भाषा संस्कृतं नारी भाषा संस्कृतं नारीणां भाषा नारी भाषा न तत्र दीर्घः भवेत् नारी भाषा भवेत् नारी भाषा का न अरिभाषा संस्कृतम् अन्यासां भाषाणाम् हरिः अस्ति किन्तु संस्कृत भाषायाः हरिः न भवेत् तदर्थम् अस्माभिः साधनं कर्तव्यं
नारीभाषा संस्कृतं दूरभाषा संस्कृतं शूरभाषा संस्कृतं दूरभाषा संस्कृतं भवति दूरभाषा इति न चिन्तनीयं दूरभाषा इति पदं संस्कृतं तथैव दूरभाषा इति पूर्वमेव आसीत् आकाशवाणी एवं नाटकेषु बहुत्र दूरवाणी दूरभाषाम् अस्ति अतः दूरभाषा संस्कृतं शूरभाषा संस्कृतं निकटभाषा संस्कृतं हृदयभाषा सर्वेषां मातृभाषाः जन्मतः भवन्ति किन्तु जन्मनः पूर्वभाषा एका वर्तते सा अत्यन्तम् आत्मनः सन्निहिता भवति आत्मभाषा निकटभाषा संस्कृतं प्रकटभाषा संस्कृतं नतैव तस्याः प्रकटनं कर्तव्यं मध्यमा वाक् संस्कृतम् अध्ययन दिक् संस्कृतं पूर्वकाले अध्ययनम् इत्युक्ते संस्कृत अध्ययनम् आसीत् अतः अध्ययनस्य दिक् संस्कृतं किमपि दिक् नास्ति इत्युक्ते दिङ्मूढः भवति अस्ति अध्ययनं संस्कृतस्य इति वयं प्रयोगं कुर्मः मध्यमा वाक् संस्कृतं ये पशवः पक्षिणः भाषणं कुर्वन्ति तत् संस्कृतमेव तत् कथं संस्कृतम् इत्युक्ते अम्बा इति वदति गौः भोः इति वदति शुनकः द्वौ एव पूजयामः इतर उदाहरणम् अनन्तरं पश्यामः अनन्तरं मध्यमा वाक् संस्कृतं विधिरयं खलु संस्कृतं निधिरयं खलु संस्कृतं विधिरयं खलु संस्कृतं निधिरयं खलु संस्कृतं ममैव कार्यस्य अहमेव विलम्बं करोमि अतः यावत्पर्यन्तं विलम्बं कर्तुं शक्तः तावत्पर्यन्तं विलम्बं कृतवान् इदानीं शालभाषा इत्युक्तं शालभाषा